గోవింద పుండరికాక్ష గోవింద గోవింద హరి గోవింద గోకుల నందన గోవింద. పశుపాలక శ్రీ గోవింద. ओम नमो वेंकटेश्वराय नमः। श्री वेंकटेश्वर ब्रह्मोत्सव के क्रम में अभी हम स्नपन तिरुमंजनम का दर्शन करने जा रहे हैं। श्री वेंकटेश्वर स्वामी के वार्षिक ब्रह्मोत्सव 2024 के अवसर पर कल से आयोजित इस ब्रह्मोत्सव के आयोजन के क्रम में आज दूसरे दिन तो हमने सुबह दर्शन किया था लघु शेष वाहन का और अभी हम स्नपन तिरुमंजनम का दर्शन कर रहे हैं। तो तिरुमला तिरुपति देवस्थानम श्री वेंकटेश्वर भक्ति चैनल की ओर से आज इसका सीधा प्रसारण तिरुमला दिव्य धाम से हो रहा है। श्री श्रीनिवास का आप दर्शन कर रहे हैं। तिरुमंजनम जो स्वपन तिरुमंजनम का दर्शन आप कर रहे हैं। तिरुमला में आयोजित इस स्नपन तिरुमंजनम उत्सव की बड़ी विशिष्टता है। स्वर्ण आभूषणों से सदा सज्जित मलयप्पा स्वामी उनकी दोनों देवियों सहित श्रीदेवी और भूदेवी सहित उत्सव के एक पखवाड़े के पूर्व ही बाहर लाए जाते हैं। आप दर्शन कर रहे हैं अभी स्नपन तिरुमंजनम उत्सव का। तो पुजारी तो आपको दर्शन करवा रहे हैं इस उत्सव का। तो इस कल्याण मंडप में प्रतिष्ठित श्रीदेवी भूदेवी सहित श्री श्रीनिवास का आज स्नपन तिरुमंजनम के अवसर पर 108 रजत पात्रों में रखे गए कुशोदक रत्नोदक क्षीरोदक आदि विभिन्न द्रव्यों से 12 विभिन्न द्रव्यों के नवदलों से पंच सूक्त मंत्रोच्चारणों के बीच यह दिव्य स्नान करवाया जाता है। तो इस उत्सव के आयोजन का दर्शन आप श्री वेंकटेश्वर भक्ति चैनल के माध्यम से कर रहे हैं। तो ब्रह्मोत्सव तो श्री वेंकटेश्वर स्वामी जो कलयुग के प्रत्यक्ष देवता माने जाते हैं, तो उनके लिए ब्रह्मोत्सव का आयोजन स्वयं ब्रह्मा द्वारा आयोजित आयोजन के रूप में यह माना जाता है और सप्तगिरिवास श्रीनिवास के रूप में विराजमान है। तो उनका दिव्य स्नान करवाया जा रहा है। तो आज स्नपन तिरुमंजनम का दर्शन हम कर रहे हैं। तो सप्तगिरीश शेषाचल पर विराजमान श्री श्रीनिवास अखिल कोटि ब्रह्मांड नायक के रूप में स्नपन तिरुमंजनम का हम दर्शन कर रहे हैं। तो इस उत्सव के अवसर पर तो ब्रह्मोत्सव जो वार्षिक आयोजन होता है, इस उत्सव के अवसर पर समय समय पर आयोजित होने वाले पुण्य स्नानों में स्नपन तिरुमंजनम का विशिष्ट महत्व है। तिरुमला दिव्य धाम श्री वेंकटेश्वर का दर्शन आप सीधा कर रहे हैं। तो आप स्वर्ण आभूषणों से अलंकृत और तमाम पुष्पों से पुष्पमालाओं से अलंकृत श्री श्रीनिवास का दिव्य दर्शन कर रहे हैं। वार्षिक ब्रह्मोत्सवों के अवसर पर श्री वेंकटेश्वर का तो इस रूप में दर्शन करना परम सौभाग्य है। दोनों तरफ आप देख रहे हैं श्रीदेवी और भूदेवी दोनों उनकी देवेरियां हैं। उनकी देवियों के साथ दिव्य दर्शन दे रहे हैं श्री श्रीनिवास श्री वेंकटेश्वर। तो तमाम आचार्यगण उनका अभिषेक उत्सव करने की तैयारी कर रहे हैं। आप दर्शन कर रहे हैं शेष की छाया में विराजमान श्री वेंकटेश्वर
श्रीदेवी भूदेवी का दर्शन कर रहे हैं। तो इस पुण्य ब्रह्मोत्सव के अवसर पर स्नपन तिरुमंजनम का दर्शन आपको श्री वेंकटेश्वर भक्ति चैनल सुलभ करवा रहा है। तो उत्सव के दौरान समय समय पर आयोजित होने वाले स्नान उत्सवों में, पुण्य उत्सवों में तो तिरुमंजनम, स्नपन तिरुमंजनम की बहुत बड़ी विशिष्टता है। श्री वैकानस दिव्य आगम शास्त्रों के अनुसार आचार्यगण इस स्नपन तिरुमंजनम का आयोजन करते हैं। आप दर्शन कर रहे हैं तो उनकी दिव्य मंगल हारती का आप दर्शन कर रहे हैं। श्री श्रीनिवास के इस स्नपन तिरुमंजनम के अवसर पर तो उनकी पुण्य दिव्य आरती उतारी जा रही है। तो उनके स्नपन तिरुमंजनम की तैयारी के अवसर पर सबसे पहले स्वामी की आरती उतारी जा रही है और इन दिव्य उदकों का तो दर्शन आपको करवाया गया है, जिनके माध्यम से उनका पुण्य दिव्य स्नपन तिरुमंजनम करवाया जाता है। आप दर्शन कीजिए इस मंगल आरती का और आप दर्शन कर रहे हैं श्री श्रीनिवास श्रीदेवी भूदेवी का अभी स्नपन की जो व्यवस्था हो रही है। तो तमाम पुण्य उदकों से उनका अभी स्नपन तिरुमंजनम का आयोजन हो रहा है। तो इस पुण्य उत्सव के आयोजन के क्रम में तमाम उदकों और द्रव्यों से उनका जो तिरुमंजनम करवाया जाता है। तो इस अवसर पर आप देख रहे हैं वैकानस भागवत शास्त्र के अनुरूप निर्विघ्न रूप से इस उत्सव के आयोजन के लिए और स्वामी जी की जो इस अवसर पर तो स्नान करवाया जाता है, पुण्य स्नान करवाया जाता है। तमाम दिव्य उदकों के माध्यम से उनका जो स्नपन तिरुमंजनम का जो आयोजन हो रहा है तो इसका आप दर्शन कर रहे हैं। वेद मंत्रों के साथ उनका अभिवादन करते हुए इस उत्सव का आयोजन किया जाता है। आप श्री देवी का दर्शन कर रहे हैं, स्वर्ण अलंकृत, स्वर्ण मालाओं से अलंकृत और पुण्य पुष्पों से अलंकृत श्री देवी और भूदेवी सहित मलयप्पा, श्री श्रीनिवास, श्री वेंकटेश्वर कोटि कोटि नामों से पुकारे जाने वाले श्री वेंकटेश्वर और भक्तों के गोविंद नामों के बीच में दर्शन देने वाले श्री वेंकटेश्वर का जो स्नपन तिरुमंजनम श्रीवारी वार्षिक ब्रह्मोत्सव के अवसर पर जो आयोजित हो रहा है तो उसका दिव्य दर्शन आप कर रहे हैं। तो ये स्नपन तिरुमंजनम में विभिन्न द्रव्यों का प्रयोग किया जाता है। हल्दी, चंदन, गौ दूध, दही, घी, शहद सहित आदि पवित्र सुगंध द्रव्यों से स्वामी जी का तिरुमंजनम की तैयारी की जा रही है। तो आप दर्शन कर रहे हैं तो उस दिव्य मूर्ति का, श्री वेंकटेश्वर का, उनके ब्रह्मोत्सव जो स्वयं ब्रह्मा उपस्थित होकर जिस उत्सव का आयोजन करते हैं, हर पल ऐसे उत्सवों के आराध्य श्री वेंकटेश्वर का वार्षिक ब्रह्मोत्सव अत्यंत महत्वपूर्ण उत्सव होता है, जिसके अवसर पर आप श्री तिरुमंजनम का जो आयोजन आज दूसरे दिन दोपहर के समय आयोजित हो रहा है, जिसका दिव्य दर्शन आप कर रहे हैं। तमाम आचार्यगण, आलवारगण तो उनका स्नपन तिरुमंजनम की तैयारी कर रहे हैं। आप दर्शन कर रहे हैं तो शेष नाग की छाया में विराजमान श्री श्रीनिवास श्रीदेवी भूदेवी सहित आपको दर्शन दे रहे हैं। तो उनका स्नपन तिरुमंजनम तमाम पुण्य
पवित्र सुगंध द्रव्यों से किया जाता है। और वैखानस आगम शास्त्रों के अनुसार क्षीर स्नपन से, गौ दूध से, अभिषेक से, सोमयाग जैसे सुफल स्वामी जी के अभिषेक से प्राप्त होता है। आप दर्शन कर रहे हैं तो उस शेष का, तो शेष की छाया में विराजमान श्री वेंकटेश्वर का, शेष को विशेष भक्त के रूप में तो श्री महाविष्णु के पास हमेशा स्थान प्राप्त है। तो उसी शेष की छाया में आज आप दर्शन कर रहे हैं। धूप दीप नैवेद्यों के साथ आयोजित इस विशिष्ट स्वपन तिरुमंजनम का आप दर्शन कर रहे हैं। आचार्यगण धूप से श्रीदेवी भूदेवी सहित मलयप्पा श्री श्रीनिवास की आराधना कर रहे हैं। आप उनका दर्शन कर रहे हैं। तो वैखानस आगम शास्त्रों के अनुसार ही ये तमाम उत्सव आयोजित किए जाते हैं। और वार्षिक ब्रह्मोत्सव के आयोजित होने वाले इस स्नपन तिरुमंजनम की बड़ी विशिष्टता है। आप उनकी दिव्य आरती उतारते हुए आचार्यों का आप दर्शन कर रहे हैं। श्री श्रीनिवास श्रीदेवी भूदेवी का दर्शन स्नपन तिरुमंजनम के इस विशिष्ट उत्सव के आयोजन के अवसर पर आप दर्शन कर रहे हैं। तो इस विशिष्ट दर्शन का तो सौभाग्य हमें श्री वेंकटेश्वर भक्ति चैनल सुलभ करा रहा है। तो दही से स्नान करने से यजुर्वेद अध्ययन का सुफल होता है। मधु से अभिषेक से ऋग्वेद अध्ययन का सुफल मिलने की बात वैखानस आगम शास्त्रों में मिलता है। सुवर्ण बर्तनों में तमाम सुगंध द्रव्यों को स्वामी जी के समक्ष रखे गए हैं और उनका अभिषेक की तैयारी की जा रही है। ये जो आज ब्रह्मोत्सव के अवसर पर आयोजित तो इस स्वप्न तिरुमंजनम उत्सव की बड़ी विशिष्टता है। तो इन तमाम सुगंध द्रव्यों में स्वामी जी के जो स्नान करवाया जाता है उनकी दोनों देवेरियों के साथ, तो ये स्वामी जी उत्साह के साथ भक्तों के बीच ब्रह्मोत्सव के अवसर पर तमाम वाहनों पर आरूढ़ होकर दर्शन देते हुए थके रहते हैं। तो स्नपन तिरुमंजनम से उनका उत्साह बढ़ जाता है। भक्तों की कृपा कटाक्ष के लिए तमाम उत्साह के साथ वे तैयार रहते हैं हमेशा। श्री वेंकटेश्वर भक्ति चैनल के माध्यम से श्री वेंकटेश्वर स्वामी के ब्रह्मोत्सवों का प्रत्यक्ष प्रसारण हो रहा है। हम सब टीवी के पर्दे के सामने बैठकर स्वामी जी के स्नपन तिरुमंजनम का दिव्य दर्शन श्री श्रीनिवास की अपार कृपा कटाक्ष की वजह से ही कर पा रहे हैं। तो धूप से तो स्वामी जी को इस अवसर पर तो आपको विंजामर की सेवा की जा रही है और धूप से तो उनको तो स्नपन का उष्णता भी दी जा रही है। और आप देख रहे हैं विंजामरों के बीच दर्शन दे रहे हैं श्री श्रीनिवास। तो पुष्पालंकृत श्री श्रीनिवास स्वर्णाभरणों से आकर्षित भक्तों को आकर्षित करने वाले श्री देवी भूदेवी सहित विराजमान श्री वेंकटेश्वर की तो पूजा अर्चना जो ब्रह्मोत्सव के अवसर पर आयोजित होती है, इसकी बहुत बड़ी विशिष्टता है। तो ये स्वपन तिरुमंजनम तो बहुत ही बड़ा विशिष्ट उत्सव है। तो लगातार 2-3 घंटों तक आयोजित होने वाले इस उत्सव में तो आचार्यगण अर्चकगण स्वामी जी की आरती उतार कर मंत्रोच्चारणों के साथ तमाम सेवाओं के साथ स्नपन तिरुमंजनम
का आवश्यक उपचार कर रहे हैं, स्नपन याचनम कर रहे हैं, स्नपन के लिए स्वामी जी की आज्ञा पा रहे हैं और विराजमान होने वाले स्वामी जी की आज्ञा लेकर वे तो आज के इस स्नपन उत्सव की तैयारी कर रहे हैं। तो स्वामी जी को प्रसन्न चित्त करने के लिए उनकी सेवा आराधना करके उनकी आज्ञा ली जा रही है। आप दर्शन कर रहे हैं इस विशिष्ट उत्सव के अवसर पर, तो उनका जो यहाँ पे दर्शन करवाया जा रहा है, तो ये सारे इस उत्सव की विशिष्ट जो आयोजन है और स्वामी जी की आज्ञा लेने के अवसर पर तो किए जाने वाले आरंभिक तो ये उत्सव है। और स्वामी जी की आज्ञा पाकर तो दिव्य वैखानस आगम शास्त्रों के अनुसार स्वामी जी को पाद्य अर्घ्य आचमनम जैसे उपचारों को स्वामी जी को अर्पित करते हैं। और आप देख रहे हैं इस अवसर पर जो इस मंडप का जो अलंकार किया गया है तमाम पुष्पों से, तो ऐसे अलंकृत मंडप में तो स्वामी जी का आप दर्शन कर रहे हैं इस स्वपन तिरुमंजनम कार्यक्रम के अवसर पर। तो इस दिव्य उत्सव के दौरान हम तमाम तो उनकी सेवा शुश्रूषा जो उनके दिव्य भक्तों के द्वारा की जाती है। और इस अवसर पर हम देख रहे हैं इस क्रम में तो तमाम एक तो दंत दावन, जिह्वा शोधन, मुख प्रक्षालन इत्यादि उपचार करवाते हैं और अभ्यंगन स्नान के लिए ताइल आचार करके तो उनको तैयार किया जाता है और तमाम सुगंध द्रव्यों तीर्थों से स्वामी जी का अभिषेक करते हैं। तो उसी क्रम में अभी उनका अभिषेक करने का क्रम का दर्शन आप इस तिरुमंजनम के अवसर पर देख रहे हैं। स्नपन तिरुमंजनम के अवसर पर श्री वेंकटेश्वर का इस प्रकार का दर्शन तमाम पापों को दूर करता है। श्री वेंकटेश्वर भक्ति चैनल के माध्यम से श्री वार्षिक ब्रह्मोत्सव के अवसर पर तो स्नपन तिरुमंजनम का हमें यह दर्शन सुलभ हो पा रहा है। दुनिया के कोटि कोटि भक्तों को श्री श्रीनिवास का दिव्य दर्शन इस अवसर पर सुलभ कराया जा रहा है। हम सबको शरण देने के लिए सदा तत्पर श्री श्रीनिवास समस्त भव बंधनों से आसानी से मुक्ति देने के लिए अपने अभय हस्तों से अपने चरणों की तरफ इशारा करते हुए हमें मुक्ति देने के लिए उनके श्री चरणों में आह्वान करते हैं। आप तमाम आचार्यों को वहाँ दर्शन कर रहे हैं। श्री श्रीनिवास के इस उत्सव के अवसर पर वे तमाम अर्चना की तैयारी कर रहे हैं, तिरुमंजनम की तैयारी कर रहे हैं। स्वामी जी के दर्शन स्मरण से समस्त पापों से मुक्त होकर पुण्यार्जन कर रहे हैं। तो इस स्नपन तिरुमंजनम का दर्शन करने से हमारे समस्त पाप स्वामी जी के द्वारा हो जाता है।
यच्च भव्यम् उतामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा अतोऽध्यायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतम् दिवि पादूर्ध्व उदयित्पुरुषः पादोऽस्येह भवात् पुनः तो विश्वं वयक्रामत् शासनानशने अभि तस्माद्विराडजायत विराजो अधिपूरुषः जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः पुरुषेण हविषा देवा यज्ञमतन्वत सन्तो अस्यासीदाज्यम् ग्रीष्म इत्थमः शरद्भविः सप्तास्यासन् परिधयः सप्तदमिधः कृताः देवा यद्यज्ञं तन्वानाः अबद्धन् पुरुषं पशुम् यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमक्रतः तेन देवा अयजन्त साध्यार्षयश्च ये तस्माद्यज्ञात् सर्वहुतः सम्भृतं बृहदाज्यम् पशुगस्तागश्चक्रे वायव्यान् अरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः ऋजसामानि जज्ञिरे दागोंसि जज्ञिरे तस्मात् यजोस्तस्मादजायत तस्मादश्वा अजायन्त ये केचोभयादतः गावोह जज्ञिरे तस्मात् तस्माज्जात अजावयः यत्पुरुषं यदधुः प्रतिधा व्यकल्पयन् मुखं किमस्य कौ बाहू गावोरोपादावुच्येते ब्रह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरू तदस्य यद्वैश्यः त्यागो श्रोत्र अजायत चन्द्रमा मनसो जातः चक्षुः अजायत मुखादिन्द्रश्चाग्निश्च प्राणात् वायुरजायत नाभ्या आसीदन्तरिक्षम् कृष्णोत्यौ समवर्तत अभ्यां भूमिर्दिशः श्रोत्रात् तथा लोकाघो अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णन्तमदस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ति धाता पुरस्ताद्यमुदा जहार शक्रः प्रभिद्वान् प्रदिशश्च तस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः अभ्यः सम्भूतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः
परस्तात् त्वमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असनुवशे ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषाणा अमुं मनिषाणा सर्वं मनिषाणा ॐ सहस्रशीरुषं देवं विश्वाक्षं विश्वशम्भुवम् विश्वन्नारायणं देवमक्षरं परमं प्रभुम् विश्वतः परमन्नित्यं विश्वन्नारायणगो हरिम् विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरगो शाश्वतगो शिवमच्युतम् नारायणं महाज्ञेयं विश्वात्मानं परायणम् नारायण परं ब्रह्म तत्त्वन्नारायणः परः नारायण परो ज्योतिरात्मा नारायणः परः यच्च किञ्चित् जगद्यस्मिन् दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगो समुद्रे तं विश्वशम्भुवम् पद्मकोशप्रतीकाशगो हृदयं चाप्यधोमुखम् अधो निष्ट्यावितस्यान्तो नाभ्यामुपरि तिष्ठति हृदयं तद्विजानीयाद्विश्वस्यायतनं महत् सन्ततगो शिलाभिस्तुलम्बत्या कोशसन्निभम् तस्यान्तेषु शिरगो सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो मुखः सोऽग्रभुग्विभजन् तिष्ठन्नाहारमजरः कविः सन्तापयति स्वं देहमापादतलमस्तकम् तस्य मध्ये वह्निशिखा अणीयोर्ध्वा व्यवस्थितः नीलतो यतमध्यस्था विद्युल्लेखेव भास्वर नीवारशूकवत्तन्वी पीताभास्यात्तनोपमा तस्य शिखाय मध्ये परमात्मा व्यवस्थितः स ब्रह्मा स शिवः सेन्द्रः सोऽक्षरः परमस्वराट् ऋतगो सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमः ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोर्नुतं वीर्याणि प्रवोचय्यः
पार्थिवानि विममे रजागोऽसिजो अस्कभाजदुत्तरगो तथस्थं विचक्रमाणस्त्रेधो रुगाय विष्णोरराटमसि विष्णो पृष्ठमसि विष्णोऽश्न्यप्त्रे स्थो विष्णो स्योरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा तदस्य प्रियमभिपाथो अस्याम् नरो यत्र देवयवो मदन्ति गुरुक्रमस्य स हि बन्धुरित्था विष्णो पदे परमे मध्व उत्सः तद्विष्णुस्तवते वीर्याय मृगो न भीमः कुचरो गिरिष्ठाः यस्योरुषु त्रिषु विक्रमणेषु अधीक्षियन्ति भुवनानि विश्वा परो मात्रया तनुवावृधाना न ते महित्वमन्वश्नुवन्ति उभेते विद्मरजसी पृथिव्या विष्णो देवत्वम् परमस्य वित्से चक्रमे पृथिवीमेष एताम् क्षेत्राय विष्णुर्मनुषे दशस्यन् ध्रुवासो अस्य कीरयोजनासः क्षितिनो सृजनिमाचकार निर्देवः पृथिवीमेष एताम् विचक्रमे शतर्चसं महित्वा विष्णुरस्तु तव सस्तवीयान् द्वेषज्ञः यस्य स्थविरस्य नाम अतो देवा अवन्तु नो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समोढमस्य पागं सुरे पदा विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन् विष्णोः कर्माणि पश्यत यतो व्रतानि पस्पशे इन्द्रस्य युज्य सखा विष्णोः परमं पदगो सदा पश्यन्ति सूरयः दिवीव चक्षुराततम् तद्विप्रासो विपन्यवो जागृवागो समिन्धते विष्णोर्यत्परमं पदम् हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजाम् चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीम् यस्यां हिरण्यं विन्देयङ्गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीम् श्रियं देवीमुपह्वये श्रीर्मा देवीर्जुषताम् सोऽस्मितां हिरण्यप्राकारामार्द्राञ्ज्वलन्तीं तृप्तां तर्पयन्ती पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियम् चन्द्रां प्रभासां यशसाज्वलन्तीं श्रियं लोके देवजुष्टामुदाराम् तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यताम् त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या लक्ष्मीः उपैतुमान् देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्ति
कीर्तिमृद्धिं ददातु मे पिपासामलाञ्ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्णुत मे गृहात् गन्धद्वारान् दुराधर्षान् नित्यपुष्टाङ्करीषिणीम् ईश्वरीणो सर्वभूतानां तामिहोपक्वये श्रियम् मनसः काममाकूतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीरयता यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्लीतवस मे गृहे च देवीं मातरं श्रियं वासय मे कुले आर्द्राण्यः करिणीं यष्टिं पिङ्गळां पद्ममालिनीम् चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीम् सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां महावह जातवेदो लक्ष्मीमनपगामिनीम् यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानः पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी विष्णुप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व श्रिये जातः श्रिया निरीयाय श्रियं वयोजरितृभ्यो दधाति श्रियं वसान अमृतत्वमायन् भवन्ति सत्यासामिथामितद्रौ श्रिय एवैनं तच्छ्रियामा दधाति सन्ततमृचा वषट्कृत्यं सन्तत्यै सन्धीयते प्रजया पशुभिः एवं वेद ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् भूमिर्भूम्नाद्यौर्वरिणात्तरिक्षं महित्वा उपस्थिते देव्यदितेऽग्निमन्नादमन्नाद्यायादधे आयङ्घोः पृश्निरक्रमीदसनन् मातरं पुनः पितरं च प्रयन् सुवः त्रिगोशद्धाम विराजति वाक्पतङ्गाय शिश्रिये प्रत्यस्य वहद्युभिः अस्य प्राणादपानत्यन्दश्चरति रोचना यक्षन्महिषः सुवः यत्वा क्रुद्धः परोपमन्युना यदवर्त्या कल्पमग्ने तत्तव पुनस्त्वोद्दीपयामसि यत्ते मन्युपरोक्तस्य पृथिवी मनुदध्वसि आदित्या विश्वे तद्देवा वसवश्च समाभरन् मेदिनी देवी वसुन्धरा
स्यात्वसुधा देवी वासवी ब्रह्मवर्चसः पितॄणां श्रोत्रं चक्षुर्मनः देवी हिरण्यगर्भिणी देवी प्रसोदरी सदने सत्यायने सीदा समुद्रवती सावित्री हनो देवी मह्यये महोधरणी शृंगे शृंगे यज्ञे यज्ञे बिभीषणी इंद्रपत्नी व्यापिनी सुरसरिहा वायुमती जलशयनी श्रियं धाराजा सत्यं वो परिमेदिनी वो परिधत्तङ्गाया विष्णुपत्नीं महीं देवीं माधवीं माधवप्रिया लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभाम् धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नोधरा प्रचोदयात् धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नोधरा प्रचोदयात् शृण्वन्ति श्रोणाममृतस्य गोपान् पुण्यामस्य उपशृणोमि वाचम् महीं देवीं विष्णुपत्नीमजूर्याम् प्रतीति मे नागो हविषायजामः मेधा विष्णुरुगायो विचक्रमे महीं दिवं पृथिवीमन्तरिक्षम् श्रोणैति श्रव इच्छमाना यज्ञश्लोकै यजमानाय कृण्वते गृणाहि तवते सवितराधिपत्यै वयस्वतेरन्तिराशान अस्तु ध्रुवादिशां विष्णुपत्न्यघोरास्येषान सहसो यामनोता बृहस्पतिर्मातरिष्वोतभाजुस्सन्धुवानामाता अभिनो गृणन्तु शम्भो दिवो धरुणः पृथिव्या अस्येषान जगतो विष्णुपत्नी शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः शन्नो मित्रः शं वरुणः शन्नो भवत्पर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरनुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशम् ऋतमवादिशम् सत्यमवादिशम् तन्मामावीत् तद्वक्तारमावीत् आवीन्मा आवीत् वक्तारम् ॐ शान्ति शान्ति शान्तिः सहनावतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः नमो वाचे याचोदिताय चानुदिता तस्यै वाचे नमो नमो वाचे वाचस्पतये नमर्षिभ्यो मन्त्रकृभ्यो मन्त्रपतिभ्यो मामामृषयो मन्त्रपतयः परा दुर्माहमृषीन् मन्त्रकृतो मन्त्रपतीन् परादा
వైశ్వదేవీం వాచముద్యాస్ శివామదస్తాంజుష్టాన్ దేవేభ్యః శర్మ మే ద్యౌ శర్మ పృథివీ శర్మ విశ్వమిదం జగత్ శర్మ చంద్రశ్చ సూర్యశ్చ శర్మ బ్రహ్మ ప్రజాపతి భూతం వదిష్యే భువనం వదిష్యే తేజో వదిష్యే యశో వదిష్యే వదిష్యే బ్రహ్మ వదిష్యే సత్యం వదిష్యే తస్మా అహమిదముపస్తరణముపస్తృణ స్తరణం మే ప్రజాయై పశూనాం భూయాదుపస్తరణమహం పశూనాం భూయాసం ప్రాణాపానౌ మృత్యోర్మాపాతం ప్రాణాపానౌ మహాశిష్టం మధుమనిష్యే మధుజనిష్యే మధు వక్ష్యామి వదిష్యామి మధుమతీం దేవేభ్యో వాచముద్యాసగుం శ్రూషేణ్యాం మనుష్యేభ్యస్తమ్మ దేవా అవంతు శోభాయై పితరోనుమదంతు ఓం శాంతి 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 తచ్చయోరావృణీమహే గాతుం యజ్ఞాయ గాతుం యజ్ఞపతయే స్వస్తిరస్తు నః స్వస్తిర్మానుషేభ్యః ఊర్ధ్వంజిగాతు భేషజం ఛన్నో అస్తు ద్విపదే చతుష్పదే ఓం శాంతి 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 షన్నో మాతః పవతాం మాతరిశ్వాసన్నస్తపతు సూర్యః అహానిశం భవంతు నశ్య గోరాత్రిః ప్రతిధీయతాం శమశానో యచ్చతు శమాదిత్య ఉదేతు నః దివానశ్యంతమా భవ సుమృడీకా సరస్వతి మాతే వ్యోమ సందృశీ ఇడాయైవాస్త్వసి వాస్తు మద్వాస్తు మంతో భూయాస్మ వాస్తోశ్చిత్స్మహ్యవాస్తు సభూయాద్యోస్మ ద్వేష్టియం చ వయం ద్విష్మః ప్రతిష్టాసి ప్రతిష్టావంతో భూయాస్మ ప్రతిష్టాయాశ్చిత్స్మహ్య ప్రతిష్టస్వ భూయాద్యోస్మాన్ ద్వేష్టియం చ వయం ద్విష్మః ఆవాతవాహి భేషజం వివాతవాహి యద్రపః పుంహి విశ్వభేషజో దేవానాం దూత ఈయసే విమౌ వాతౌ వాత సింధోరాపరావతః దక్షం మే అన్య ఆమాతు పరాజ్ఞో మాతు యద్రపః తదో వాతతే గృహే మృతస్య నిధిర్హితః తతో నో దేహి జీవసే తతో నో దేహి భేషజం తతో నో మహావహవాతావాతు భేషజం శంభోర్మయో భోర్నో హృదే ప్రణాయో ఘోషితారిషత్ ఇంద్రస్య గృహోసితం త్వా ప్రపద్యే స గుస్సాశ్వః సహయన్మే అస్తి తేన భూః ప్రపద్యే భువః ప్రపద్యే సువః ప్రపద్యే భూర్భువః సువః ప్రపద్యే వాయుం ధ్యేనార్తాన్ దేవతాం ప్రపద్యేష్మానమాఖణం ప్రజాపతేర్బ్రహ్మకోశం బ్రహ్మ ప్రపద్య ఓం ప్రపద్యే అంతరిక్షం ఉర్వంతరం బృహదగ్నయ పర్వతాశ్చ యయావాతస్వస్త్యా స్వస్తిమాంతయా స్వస్త్యా స్వస్తి మానసాని ప్రాణాపానౌ మృత్యోర్మాపాతం ప్రాణాపానౌ మామాశిష్టం మయి మేధాం మయి అగ్నిస్తేజో దధాతు మయి మేధాం మయి ప్రజాం మయీంద్ర ఇంద్రియం దధాతు
मेधां मयि प्रजां मयि सूर्यो भ्राजो दधातु युभिरक्तुभिः परिपातमस्मानरिष्टेभिरश्विना सौभगेभिः तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उत द्यौः कयानश्चित्र आभुवदूती सदा वृद्धः सखा कयाशजिष्ठया वृता तस्त्वा सत्यो मदानामगोहिष्ठमत्सदन्धसः वृधाचिदारुजेवसु अभीषणः सखीनामविता जनितॄणा शतं भवास्यूतिभिः वयस्सु पर्णा उपसेधुरिन्द्रं प्रियमेधाऋषयो नाधमानाः अपध्वान्तमूर्णुहि पूर्धिचक्षुर्मुमुध्यस्मान्निधयेव बद्धान् छन्दो देवीरभिष्टय आपो भवन्तु पीतये शय्यारभिस्रवन्तु नः ईशानावार्याणां क्षयन्तीश्चर्षणीनाम् अपो याचामि भेषजम् सुमित्राण आप ओषधयः सन्तु दुर्मित्रास्तस्मै भोजासुर्योऽस्मान् द्वेष्टियम् च भयन् विष्मः आपोहिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे यो वः शिवतमोरसस्तस्य भाजयते हनः शरीरिव मातरः स्मा अरङ्गमामवो यस्य क्षयाय जिन्वथ आपो जनयथा च नः पृथिवी शान्ता साग्निना शान्ता सा मे शान्ता शुचगोषमयतु अन्तरिक्षो शान्तं तद्वायुना शान्तं तन्मे शान्तमुं शमयतु यो शान्ता साधित्येन शान्ता सा मे शान्ता शुचगोषमयतु पृथिवी शान्तिरन्तरिक्षगो शान्तिर्यो शान्तिर्दिशः शान्तिरवान्तरदिशा शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिश्चन्द्रमाः शान्तिर्नक्षत्राणि शान्तिरापः शान्तिरोषधयः शान्तिर्वनस्पतयः शान्तिर्गौः शान्तिरजा शान्तिरश्वः शान्तिः पुरुषः शान्तिर्ब्रह्म शान्तिर्ब्राह्मणः शान्तिः शान्तिरेव शान्तिः शान्तिर्मे अस्तु शान्तिः तयाः गोशान्त्या सर्वशान्त्या मह्यं द्विपदे चतुष्पदे च शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः एह श्रेश्च ह्रीश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मोत्तिष्ठन्तमनोत्तिष्ठन्तु मामाः श्रेश्च ह्रीश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मामाः शिशुः वायुषा स्वायुषो दोषधीना घोरसेनोत्पर्जन्यस्य सुष्मेणोदस्थाममृतागुम् अनु तच्चक्षुर्देवहितं पुरस्ताच्छुक्रमुच्चरत् पश्येम शरदः शतं जीवेम शरदः शतं नन्दाम शरदः शतम् शरदः शतं भवाम शरदः शतगो शृणवाम शरदः शतं प्रब्रवाम
दशतमधीतास्याम शरदशतं ज्योच्च सूर्यं दृशे य उदगान् महदोर्नवात् विभ्राजमानस्वभिरस्य मध्यात् समावृषभो लोहिताक्षः सूर्यो विपश्चिन्मनसा पुनातु ब्रह्मणश्चोतन्यसि ब्रह्मण आणीस्थो ब्रह्मण आवपनमसि धारितेयं पृथिवी ब्रह्मणा मही धारितमेनेन महदन्तरिक्षम् दाधार पृथिवी गोसदेवाय यदहं वेद तदहं धारयाणि मामद्वेदोऽधिविस्रसतु मेधामनीषे माविशतादो समीति भूतस्य भव्यस्यावरुध्यै सर्वमायुरयाणि सर्वमायुरयाणि आभिर्गीर्भिर्यदतो न ऊनमाप्यायय हरिवो वर्धमानः यदा स्तोतृभ्यो महि गोत्रानुजासु भूयिष्ठभादो अधते स्यामा ब्रह्म प्रावादिष्मतन्नो माहासीत् ॐ शान्ति शान्ति शान्तिः शाम्याख्यास्यामः वर्णस्वरः मात्राबलं सामसन्तानः युक्तशीक्षाध्यायः सह नौ यशः सहनौ ब्रह्मवर्चसम् अथातस्य दोहिताया उपनिषदं याख्यास्यामः पञ्चस्वधिकरणेषु अधिलोकमधिद्यौतिषमधिविद्यमधिप्रजमध्यात्मम् तामः सगोहिता इत्याचक्षते अथाधिलोकम् पृथिवी पूर्वरूपम् द्यौरुत्तररूपम् आकाशः सन्धिः वायुस्सन्धानम् इत्यधिलोकम् अथाधिज्योतिषम् अग्निः पूर्वरूपम् आदित्य उत्तररूपम् आपः सन्धिः वैद्युतसन्धानम् इत्यधिज्योतिषम् अथाधिविद्यम् आचार्यः पूर्वरूपम् अन्तेवास्युत्तररूपम् विद्यासन्धिः प्रवचनगोसन्धानम् इत्यधिविद्यम् अथाधिप्रजम् माता पूर्वरूपम् पितोत्तररूपम् प्रजासन्धिः प्रजननगोसन्धानम् इत्यधिप्रजम् अथाध्यात्मम् अधराहनुः पूर्वरूपम् उत्तराहनुरुत्तररूपम् वाक्सन्धिः जिह्वासन्धानम् इत्यध्यात्मम् इति मामः सगोहिताः एवमेता महासगोहिता व्याख्याता वेदा सन्धीयते प्रजया पशुभिः ब्रह्मवर्चसेनान्नाद्येन सुवर्गेण लोकेन यश्छन्दसा वृषभो विश्वरूपः छन्दोभ्योऽध्यमृतात् सम्बभूव समेन्द्रमेधया स्पृणोतु अमृतस्य देवधारणो भूयासम् शरीरं मे वितरुषणम् जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरि विश्रुवम् ब्रह्मणः कोशोऽसि मेधया पिहितः श्रुतं मे गोपाय आवहन्ति वितन्वाना वाणातीरमात्मनः वासागुंसि मम गावश्च अन्नपाने च सर्वदा ततो मे श्रियमावह लोमशां पशुभिः सह स्वाहा आमाय
यन्तरायन्तु ब्रह्मचारिणः स्वाहा यशोजने सानि स्वाहा श्रेयानवस्य सोऽसानि स्वाहा तन्त्वा भग प्रविशानि स्वाहा समाभग प्रविश स्वाहा तस्मिन् सहस्रशाखे भगाहं त्वयि मृजे स्वाहा यथापः प्रमतायन्ति यथा मासाहर्जरम् एवं मां ब्रह्मचारिणः भ्रातरायन्तु सर्वतः स्वाहा प्रतिपेशोऽसि प्रमाभाहि प्रमापद्य स्वाहा भूर्भुवः सुभरिति वा एतास्तिस्रो व्याहृतयः तासामोहस्मैताञ्चतुर्थी महाजमस्यः प्रवेदयते मह इति तद्ब्रह्म स आत्मा अन्यन्या देवताः भूरिति वा अयं लोकः भुव इत्यन्तरिक्षम् सुवरित्यसौ लोकः मह इत्यादित्यः आदित्येन माम सर्वे लोका महीयन्ते भूरिति वा अग्निः भुव इति वायुः परित्यादित्यः मह इति चन्द्रमाः चन्द्रमसा वाव सर्वाणि ज्योतिगोषि महीयन्ते भूरिति वा ऋचः भुव इति सामानि सुवरिति यजोगोषै मह इति ब्रह्म ब्रह्मणा वाव सर्वे वेदा महीयन्ते भूरिति वै प्राणः भुव इत्यपानः सुपरिति व्यानः मह इत्यन्नम् अन्नेन वाव सर्वे प्राणामहीयन्ते एताश्चतस्रश्चतुर्धा चतस्रश्चतस्रो व्याहृतयः आयो वेद स वेद ब्रह्म सर्वे एस्मै देवा बलिमावहन्ति य एषोऽन्तर्हृदयाकाशः तस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण तालुके य एष स्तन इवावलम्बते यत्रासौ केशान्तो विवर्तते यदीरुषकपाले सूरित्यग्नौ प्रतितिष्ठति भुव इति वायौ परित्यादित्ये मह इति ब्रह्मणि आप्नोति स्वाराज्यम् आप्नोति मनतस्पतिम् वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्म सत्यात्म प्राणारामं मनानन्दम् शान्तिरमृद्धममृतम् इति प्राचीनयोग्योपास्वा पृथिव्यन्तरिक्षन्द्योर्दिशो वान्तरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आपवोषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् अथाध्यात्मा प्राणो व्यानोपान उदानः समानः चक्षुश्रोत्रं मनो वाक् कर्ममागो सर्गस्तावास्थिमज्जा एतदधिविधाय ऋषिरवोचत् पाङ्क्तं वा इदगो सर्वम् पाङ्क्तेनैव पाङ्क्तज्ञः
शृणोतीति ओमिति ब्रह्मा ओमितेदगोदर्वम् ओमित्येतदनुकृतिः स्म वा अप्यो श्रावयेत्याश्रावयन्ति ओमिति समानि गायन्ति ओघोषोमिति शस्त्राणि शगोसन्ति ओमित्यत्पर्युः प्रतिघरम् प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मणः प्रवक्ष्यन्नाह ब्रह्मोपाप्नवानीति ब्रह्मैवोपाप्नोति ऋतं च स्वाध्याय प्रवचने च सत्यञ्जस्वाध्याय प्रवचने च तपश्च स्वाध्याय प्रवचने च तमश्च स्वाध्याय प्रवचने च तमश्च स्वाध्याय प्रवचने च अग्नयश्च स्वाध्याय प्रवचने च अग्निहोत्रं च स्वाध्याय प्रवचने च अतिथयश्च स्वाध्याय प्रवचने च मानुषं च स्वाध्याय प्रवचने च प्रजा च स्वाध्याय प्रवचने च प्रजनश्च स्वाध्याय प्रवचने च प्रजादिश्च स्वाध्याय प्रवचने च सत्यमिति सत्यवचाराधीतरः तप इति तपो नित्यः पौरुषिष्टिः स्वाध्याय प्रवचने एवेति नाको मौद्गल्यः तद्धितपस्तद्धितपः अहं वृक्षस्य रेरिव कीर्तिः पृष्ठं गिरेरिव ऊर्ध्वपवित्रो वाजिनीव स्वमृतमस्मि द्रविणगोपवर्चसो सुमेधा अमृतोक्षितः इति त्रिशङ्कोर्वेदानुवचनो वेदमनोच्याचार्योऽन्ते वासिनमनुषास्ति सत्यं धर्मं चरा स्वाध्याय अन्ना प्रमदः आचार्याय प्रियं धनमाहृत्य प्रजातन्तुं मा व्यवच्छेत्सि सत्यान्न प्रमतव्यम् धर्मान्न प्रमदितव्यम् कुशलान्न प्रमदितव्यम् भूत्यैन प्रमदितव्यम् स्वाध्याय प्रवचनाभ्यान्न प्रमदितव्यम् देवपितृकार्याभ्यान्न प्रमदितव्यम् मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवद्यानि कर्माणि तानि सेवितव्यानि नो इतराणि यान्यस्माकगो सुचरितानि तानि त्वयोपास्यानि नो इतराणि एके चास्मच्छ्रेयागोऽसो ब्राह्मणाः तेषां त्वयासनेन प्रश्वसितव्यम् श्रद्धया देयम् अश्रद्धया देयम् श्रिया देयम् धिया देयम् धिया देयम् संविदा देयम् अथ यदि ते कर्म विचिकित्सा वा वृत्तविचिकित्सा वा स्यात् ये तत्र ब्राह्मणाः सम्मऋषिणः युक्ता अयुक्ताः अलूक्षा धर्मकामाः स्युः यथा ते तत्र वर्तेरन् तथा तत्र वर्तेथाः आख्यातेषु ये तत्र ब्राह्मणाः सम्मऋषिणः युक्ता अयुक्ताः अलूक्षा धर्मकामाः स्युः यथा ते तेषु वर्तेरन् तथा तेषु वर्तेथाः
एष आदेशः एष उपदेशः एष वेदोपनिषत् एतदनुशासनम् एवमुपासितव्यम् एवमुचैतदुपास्यम् शन्नो मित्रश्चं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षम् ब्रह्मवादिशम् ऋतमवादिशम् सत्यमवादिशम् तन्मामावीत् तद्वक्तारमावीत् आवीर्मा आवीद्वक्तारम् ॐ शान्तिः शान्तिः भविदाप्नोति परम् तदेशाभ्युक्ता सत्यम् ज्ञानमनन्तम् ब्रह्म यो वेद निहितं गुहायां परमे व्योमन् सोऽश्नुते सर्वान् कामान् सः ब्रह्मणा विपश्चितेति तस्माद्वा एतस्मादात्मनाकाशः सम्भूतः आकाशात् वायुः वायोरग्निः अग्नेर्तापः अभ्यः पृथिवी दिव्या ओषधयः ओषधीभ्योऽन्नम् अन्नात् पुरुषः स वा एष पुरुषोऽन्नरसमयः तस्येदमेव शिरः अयम् दक्षिणः पक्षः अयमुत्तरः पक्षः अयमात्मा इदं पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति नात्वै प्रजाः प्रजायन्ते याः काश्च पृथिवीगश्रिताः अथो अन्येनैव जीवन्ति अथैनदपि ततः अन्नगो हि भूतानाज्येष्ठम् तस्मात् सर्वौषधमुच्यते सर्वं वै तेनमाप्नुवन्ति येन्नम् ब्रह्मोपासते अन्नगो हि भूतानाज्येष्ठम् तस्मात् सर्वौषधमुच्यते भूतानि जायन्ते जातान्यन्नेन वर्धन्ते अद्यतेत्ति च भूतानि तस्मादन्नं तदुच्यत इति तस्मात् त्वा एतस्मादन्नरसमयात् अन्योऽन्तर आत्मा प्राणमयः तेनैष पूर्णः स वा एष पुरुषविध एव तस्य पुरुषविधता अन्वयम् पुरुषविधः तस्य प्राण एव शिरः यानो दक्षिणः पक्षः पान उत्तरः पक्षः आकाश आत्मा पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति प्राणन्देव अनुप्राणन्ते मनुष्याः पशवश्च ये प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यते तत्त्वमेव त आयुर्यन्ति ये प्राणम् ब्रह्मोपासते प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यत इति तस्यैष एव शारीर आत्मा यः पूर्वस्य त्वा एतस्मात् प्राणमयात् अन्योन्तर आत्मा मनोमयः तेनैष पूर्णः स वा एष पुरुषविध एव तस्य पुरुषविधता अन्वयम् पुरुषविधः तस्य यजुरेव शिरः ऋग्दक्षिणः पक्षः कामोत्
उत्तरः पक्षः आदेश आत्मा अथर्वाङ्गिरसः पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति यतो वाचो निवर्तन्ते प्राप्य मनसा सह आनन्दं ब्रह्मणो विद्वान् न बिभेति कदाचनेति तस्यैष एव शारीर आत्मा यः पूर्वस्य स्मात्वा एतस्मात्मनो मयात् अन्योऽन्तర आत्मा विज्ञानमयः तेनैष पूर्णः स एष पुरुषविध एव तस्य पुरुषविधता अन्वयम् पुरुषविधः तस्य श्रद्धैव शिरः ऋतम् दक्षिणः पक्षः सत्यमुत्तरः पक्षः योग आत्मा महः पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति विज्ञानं यज्ञं तनुते कर्माणि तनुतेऽपि च विज्ञानं देवा सर्वे ब्रह्मज्येष्ठमुपासते विज्ञानं ब्रह्म चेत् वेद तस्माच्चेन्न प्रमाद्यति शरीरे पाप्मनो हित्वा सर्वान् कामान् समश्नुत इति तस्यैष एव शारीर आत्मा यः पूर्वस्य तस्मात्वा एतस्मात् विज्ञानमयात् अन्योऽन्तरात्मानन्दमयः तेनैष पूर्णः स वा एष पुरुषविध एव तस्य पुरुषविधता वयम् पुरुषविधः तस्य प्रियमेव शिरः मोदो दक्षिणः पक्षः यदा एवैष एतस्मिन् दृश्येन मे निरुक्ते निलयने भयं प्रतिष्ठा विन्दते अथ सोभयं गतो भवति यदा एवैष एतस्मिन् नुदरमत्तरं कुरुते अथ तस्य भयं भवति तत्त्वेव भयं विदुषो मन्वानस्य तदप्येष श्लोको भवति ईशास्मात्त्वतः पवते ईशोदेति सूर्यः ईशास्मादग्निश्चेन्द्रश्च मृत्युर्धावति पञ्चम इति ईशानन्दस्य मीमागोसा भवति युवा स्यात् साधु युवाध्यायकः आदिष्ठो दृढिष्ठो बलिष्ठः अस्येयं पृथिवी सर्वा वित्तस्य पूर्णा स्यात् स एको मानुष आनन्दः ते ये शतं मानुषानन्दाः स एको मनुष्यगन्धर्वाणामानन्दः श्रोत्रियस्य च कामः तस्य ते ये शतं मनुष्यगन्धर्वाणामानन्दाः स एको देवगन्धर्वाणामानन्दः श्रोत्रियस्य च कामः तस्य ते ये शतं देवगन्धर्वाणामानन्दाः स एकः पितॄणाच्चिरलोकलोकानामानन्दः श्रोत्रियस्य च कामः तस्य ते ये शतं पितॄणा चिरलोकलोकानामानन्दाः स एक आजानजानान् देवानामानन्दः श्रोत्रियस्य च कामः तस्य ते ये शतमाजानजानान् देवानामानन्दाः एक देवानामानन्दः ये कर्मणा देवानपि यन्ति श्रोत्रियस्य
च कामः तस्य ते ये शतं कर्म देवानामानन्दाः स एको देवानामानन्दः श्रोत्रियस्य च कामः तस्य ते ये शतं देवानामानन्दः एक इन्द्रस्यानन्दः श्रोत्रियस्य च कामः तस्य ते ये शतमिन्द्रस्यानन्दाः स एको बृहस्पतिरानन्दः श्रोत्रियस्य च कामः तस्य ते ये शतं बृहस्पतिरानन्दः एकः प्रजापतेरानन्दः श्रोत्रियस्य च कामः तस्य ते ये शतं प्रजापतेरानन्दाः श्रोत्रियस्य च कामः तस्य यश्चायं पुरुषे सावादित्ये एकः य एवं वित् अस्माल्लोकात् प्रीत्य एतमन्नमयमात्मानमुपसङ्क्रामति एतं प्राणमयमात्मानमुपसङ्क्रामति एतं मनोमयमात्मानमुपसङ्क्रामति एतं विज्ञानमयमात्मानमुपसङ्क्रामति एतमानन्दमयमात्मानमुपसङ्क्रामति तदप्येतश्लोको भवति यतो वाचो निवर्तन्ते अप्राप्यमनदादः आनन्दं ब्रह्मणो विद्वान् न बिभेति कुतश्च नीति एतगो हवावन तपति किमहगो साधुना करव किमहं पापमकरवमिति तय एवं विद्वानीति आत्मानज्ञस्पृणुते ह्येवैष एते आत्मानज्ञस्पृणुते य एवं वेद इत्युपनिषदे दुर्वै वरुणिः वरुणं पितरमुपससार हि भगवो ब्रह्मेति तस्मा एतत् प्रोवाच अन्नं प्राणं चक्षुश्रोत्रं मनोवाचमिति तगोहोवाच यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत्प्रयन्त्यभिदं विशन्ति तद्विजिज्ञासस्व तद्ब्रह्मेति ततपोतप्यता ततपस्तप्त्वा ब्रह्मेति व्यजानात् अन्नाद्येव खल्विमानि भूतानि जायन्ते अन्नेन जातानि जीवन्ति अन्नं प्रयन्त्यभिदं विशन्तीति तद्विज्ञाय पुनरेव वरुणं पितरमुपससार अधीः भगवो ब्रह्मेति तगोहोवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति ततपोतप्यता ततपस्तप्त्वा प्राणो ब्रह्मेति व्यजानात् प्राणाद्येव खल्विमानि भूतानि जायन्ते प्राणेन जातानि जीवन्ति प्राणं प्रयन्त्यभिदं विशन्तीति तद्विज्ञाय पुनरेव वरुणं पितरमुपदतार अधीः भगवो ब्रह्मेति तगोहोवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति तपोतप्यता ततपस्तप्त्वा मनो ब्रह्मेति व्यजानात् मनसोऽह्येव खल्विमानि भूतानि जायन्ते मनसा जातानि जीवन्ति मनः प्रयन्त्यभिदं विशन्तीति तद्विज्ञाय पुनरेव वरुणं पितरमुपदतार अधीः भगवो ब्रह्मेति
वाच तपसा ब्रह्म विजिज्ञासस्व अपो ब्रह्मेति सतपोतप्यता सतपस्तत्वा विज्ञानं ब्रह्मेति व्यजानात् विज्ञानाध्येव खल्विमानि भूतानि जायन्ते विज्ञानेन जातानि जीवन्ति विज्ञानं प्रयन्त्यभिदं विशन्तीति तद्विज्ञाय पुनरेव वरुणं पितरमुपददार अधीः भगवो ब्रह्मेति वाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति सतपोतप्यता सतपस्तत्वा आनन्दो ब्रह्मेति व्यजानात् आनन्दाध्येव खल्विमानि भूतानि जायन्ते आनन्देन जातानि जीवन्ति आनन्दं प्रयन्त्यभिदं विशन्तीति सैषा भार्गवी वारुणी विद्या परमे व्योमन् प्रतिष्ठिता य एवं वेद प्रतिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या निन्द्यात् तत्व्रता प्राणो वा अन्नम् शरीरमन्नादम् प्राणे शरीरं प्रतिष्ठितम् शरीरे प्राणः प्रतिष्ठितः तदेतदन्नमन्ये प्रतिष्ठितम् स य एतदन्नमन्ये प्रतिष्ठितं वेद प्रतिष्ठति अन्नवानन्नादो भवति भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या अन्नपक्षीता तद्व्रतम् अपोवा अन्नम् ज्योतिरन्नादम् अप्सज्योतिः प्रतिष्ठिता ज्योतिष्यापः प्रतिष्ठिताः तदेतदन्नमन्ये प्रतिष्ठिता स य एतदन्नमन्ये प्रतिष्ठितं वेद प्रतिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या अन्नं बहुकुर्वीत तद्व्रता पृथिवी वा अन्नम् आकाशो अन्नदः पृथिव्यामाकाशः प्रतिष्ठितः आकाशे पृथिवी प्रतिष्ठिता एतदन्नमन्ये प्रतिष्ठितम् य एतदन्नमन्ये प्रतिष्ठितं वेद प्रतिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या कञ्चनवसतौ प्रत्याचक्षीता तद्व्रतम् तस्माद्यया कया च विधया मह्वन्नं प्राप्नुयात् अराध्यस्मान्नमित्याचक्षते तत्त्वे मुखतोऽस्मान्नगोराध्यते तत्त्वे मध्यतो मध्यतोऽस्मान्नगोराध्यते तत्त्व अन्ततो अन्ततोऽस्मान्नगोराध्यते य एवं वेद क्षेम इति वाची योगक्षेम इति प्राणापानयोः मेति हस्तयोः यतिरिति पादयोः मुक्तिरिति पायौ इति मानुषी समाज्ञाः अथ दैवीः तृप्तिरिति वृष्टौ फलमिति विद्युति यश इति पशुषु ज्योतिरिति नक्षत्रेषु प्रजा
ज्योतिरमृतमानन्द इत्युपस्थे सर्वमित्याकाशे प्रतिष्ठेत्युपासीता प्रतिष्ठावान् भवति तन्मह इत्युपासीता महान् भवति तन्मन इत्युपासीता मानवान् भवति तन्नम इत्युपासीता तेऽस्मै कामाः तद्ब्रह्मेत्युपासीता ब्रह्मवान् भवति ब्रह्मणः परिमर इत्युपासीता पर्येणं म्रियन्ते द्विषन्तः सपत्नाः पर्ये प्रिया भ्रातृव्याः यश्चायं पुरुषे यश्चादामादित्ये स एकः य एवं वित् अस्माल्लोकात् प्रेत्य एतमन्नमयमात्मानमुपसङ्क्रम्य एतं प्राणमयमात्मानमुपसङ्क्रम्य एतं विमयमात्मानमुपसङ्क्रम्य एतं विज्ञानमयमात्मानमुपसङ्क्रम्य एतमानन्दमयमात्मानमुपसङ्क्रम्य इमान् लोकान् कामान्निकामरूप्यनुसञ्चरन् एतत्सामगायन्नास्ति वूहा अहमन्नमहमन्नमहमन्नो अहमन्नादोऽहमन्नादः गुश्लोककृतः गुश्लोककृतः श्लोककृत् अहमस्मि प्रथमजारतास्य पूर्वं देवेभ्यो अमृतस्य न भाई यो मा ददाति स इदेव मा वाह अहं विश्वं भुवनमभ्यभवाम् वर्णज्योतिः य एवं वेद इत्युपनिषत् तस्य पारे भुवनस्य मध्ये नागस्य पृष्ठे महतो महीयान् शुक्रेण ज्योतिर्गोदितमनो प्रविष्टः प्रजापतिश्चरति गर्भे अन्तः यस्मिन्निदगो सञ्चविचेति सर्वै यस्मिन् देव अभिविश्वे निषेदुः तदेव भूतं तदुभव्यमा इदं तदक्षरे परमे व्योमन्नेनावृतं घञ्जदिवं महीं जयेनादित्यस्तपति तेजसा भ्राजसा च यमन्तः समुद्रे कवयो वयन्ति यदक्षरे परमे प्रजाः प्रसूता जगतः प्रसूदितो येन जीवान् व्यचसर्ज भूम्या यदोचदेभिः पुरुषा पशुगुश्च विवेद भूतानि चराचराणि अतः परन्नान्यदनीयसरो हि परात्परयन्महदो महान्तम् यदेकमव्यक्तमनन्तरूपं विश्वं पुरा तमतः परस्तात् वर्तन्दतु सत्यमाहुस्तदेव ब्रह्म परमङ्गवीना पूर्तं बहुधा जातं जायम विश्वं बिभर्ति भुवनस्य नाभिः तदेवाग्निस्तद्वायुस्तत्सूर्यस्तदु चन्द्रमाः तदेव शुक्रममृतं तद्ब्रह्म तदापस्स प्रजापतिः सर्वे निमेषा यज्ञिरे विद्युतः पुरुषादधि कलामुहूर्ताः काष्ठाश्चाहोरात्राश्चतुर्वशः अर्धमासामासा ऋतवः संवत्सरश्च कल्पन्ता आपः
दुघे उभे इमे अन्तरिक्षमथो सुवः नैनमूर्ध्वन्नतिर्यञ्जन्न मध्ये परिजग्रभद् न तस्येषे कश्चन तस्य नाम महत्यशः सन्दृशे तिष्ठति रूपमस्य न चक्षुषा पश्यति कश्चनैनम् हृदा मनीषा मनताभिक्लुप्तो य एनं वितुरमृता ते भवन्ति अभ्यः सम्भूतो हिरण्यगर्भ इत्यष्टौ एष हि देवः प्रदिशो नु सर्वाः पूर्वो हि जातस्त उभे अन्तः जायमानः स जनिष्यमानः प्रत्यङ्मुखास्तिष्ठति विश्वतो मुखः विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्त उत विश्वतस्मात् सम्बाहुभ्यान्नमति सम्पदत्रेर्ध्या वा पृथिवी जनयन् देव एकः येनस्तत्पश्यनु विश्वा भुवनानि विद्वा यत्र विश्वं भवत्येकनीलम् यस्मिन्निदगो सञ्च विजयितगो स ओतः प्रोतस्य विभु प्रजासु तत्वोचे अमृतन्नु विद्वान् गन्धर्वो नाम हितङ्गुहादो त्रीणि पदानि हिता गुहासु यस्तद्वेद स विदुः पिता सद् नो बन्धुर्जनिता तविधाता धामानि वेद अनानि विश्वा यत्र देवा अमृतमानशाना श्रुतिः धामान्यभ्यैरयन्त वा पृथिवी यन्ति सत्यः परिलोकात् परिदिशः परिसुवः तस्य तन्तुं विददं विसृज्य तदपश्यत्तदभवत् प्रजासु परीत्य लोकान् परीत्य भूतानि परीत्य सर्वा प्रदिशो दिशश्च प्रजापतिः प्रथमजातस्यात्मनात्मानमभिसम्बभूव तदस्पतिमद्भुतं प्रियमिन्द्रस्य काम्यम् मेधामयाशिषम् मुक्तिप्यस्पजातवेदोपघ्नन्निरृतिं मम पशूश्च मह्यमावह जीवनं च दिशो दिशा जातवेदो जाव पुरुषं जगत् विभ्रदग्नागहि श्रियामा परिपादय पुरुषस्य विद्मदहस्राक्षस्य महादेवस्य धीमहि तन्नो रुद्रः प्रचोदयात् पुरुषाय विद्महे देवाय धीमहि तन्नो रुद्रः प्रचोदयात् पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दिः प्रचोदयात् पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् वज्रनखाय विद्महे तीक्ष्णदग्नोष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् भास्कराय विद्महे महत्
प्रद्युतिकराय धीमहि तन्नादित्यः प्रचोदयात् वैश्वानराय विद्महे लालीलाय धीमहि तन्नो अग्निः प्रचोदयात् आत्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात् सहस्रपरमा देवी शतमूला शतपुरा सर्वगो हरतु मे पापं दुर्वादुस्वप्ननाशिनी काण्ड प्ररोहन्ति परुषः परी देवानो दूर्वे प्रतनु सहस्रेण शतेन च शतेन प्रतनोति सहस्रेण विरोहति तस्यास्ते देवीष्टके विधेमः हविषा वयम् अश्वक्रान्ते रथक्रान्ते विष्णुक्रान्ते वसुन्धरा धारयिष्यामि रक्षस्व मां पदे पदे भूमिर्धेनुर्धरणी लोकधारिणी उद्धृता शिवराहेण कृष्णेन शतबाहुना दिके मे पापं यन्मया दुष्कृतं कृतं ब्रह्मदत्तासि काश्यपेनाभिमन्त्रिता दिके देहि मे पुष्टिं त्वयि सर्वं प्रतिष्ठितं मृत्तिके प्रतिष्ठिते सर्वं धन्मे निर्णुत मृत्तिके हतेन पापेन गच्छामि परमां गतिम् శేషగిరీశ్వరాయ నమో. నందగోపనందనాదివందితం దంతమిందిరామనోహరం నందకారవిందశంఖచక్రశార్ంగసాధనం నాగరాడ్గిరీశ్వరం నమామి వెంకటేశ్వరం. అదిగో నందగోప నందనుడుగా అద్భుతమైనటువంటి తన యొక్క పరాక్రమ విశేషంతో విశ్వానికి చక్కగా రక్షణను, శాంతిని, ఆనందాన్ని కలిగించేటువంటి మహాత్ముడు నందగోప నందనుడుగా సనక సనందన సనత్కుమారాది బ్రహ్మర్షుల చేత నిరంతరం నమస్కరించబడుతున్నటువంటి ఆ దివ్య స్వరూపం చక్కగా దాడిమి గింజల వంటి అందమైనటువంటి పలువరుసతో చక్క తళుక్కుమనేటువంటి చిరునవ్వులు వెలయించేటువంటి ఆ శార్ంగమనేటువంటి ధనస్సుతో పరాక్రమాన్ని చూపించేటువంటి ఆ పరాక్రమశాలి నాగరాడ్గిరీశ్వరుడు, శేషాద్రి శిఖర శిరోమణిగా మహానుభావుడు ఎవడైతే వెంకటేశ్వర నామకుడుగా అద్భుతమైన రీతితో వెంకటాచల నాయకుడుగా ప్రకాశిస్తున్నాడో అటువంటి స్వామికి నమస్సుమాంజలులు అంటూ అనేక విధాలుగా భగవంతుణ్ణి కీర్తిస్తుండగా అదిగో స్వామి అత్యద్భుతమైనటువంటి వైభవంతో ప్రకృతిని తాను వశీకరించుకొని మాయాశక్తికి అధిపతిగా తాను పరమేశ్వరుడుగా, ఈశ్వరుడుగా ప్రకాశించే భగవానుడు అందమైనటువంటి చక్కని స్నపన తిరుమంజన మండపంలో చక్కనైనటువంటి అనేక విధాలైనటువంటి ప్రకృతి శక్తులే స్వయంగా
అనేక పదార్థాలుగా మారి స్వామిని సేవిస్తున్నటువంటి శుభతరుణంలో చక్కని పరిమళభరితమైనటువంటి శ్రీగంధపు అద్దకంతో కూడినటువంటి శ్రేష్టమైనటువంటి పరిమళభరితమైనటువంటి ఆ గంధ కవచాదులతో కూడిన విశేషాలను ధరించి స్వామి చక్కని కుంకుమ పువ్వు అద్దినటువంటి అద్భుతమైనటువంటి పరిమళభరితమైనటువంటి శ్రీగంధపు విశేషాలతో అత్యద్భుతమైనటువంటి ఆ కస్తూరి పరిమళాలతో కూడినటువంటి ఆ తులసి వనమాలను ధరించినటువంటి వారై అటు గోవిందుడు రాణువతో రాణులు ఇరువురు కూడా సేవా విశేషాలు స్వీకరిస్తుండగా స్వామి చక్కగా నక్షత్రహారతి రూపమైనటువంటి విశేషాన్ని స్వీకరించి తన యొక్క స్నపన తిరుమంజనంలో ఆనందాన్ని కలిగించారు సమస్తమైనటువంటి ప్రాణులకు భక్తులకు. జగత్స్వరూపం జగతాం చ కారణం జగన్నివాసం జగదేకనాయకం ఖగేశవాహం కరుణామహోదధిం నమామి సానందమమంద భక్తిమాన్. చాలా గొప్పదైనటువంటి భక్తి విశేషంతో మంగళతూర్య నాదాలతో అదిగో స్వామి కుంభహారతిని అందుకుంటూ సమస్త ప్రాణులకు సుఖాన్ని కలిగిస్తూ అభయవరద హస్తాలతో కూడిన ముద్రలతో తన పాదద్వంద్వాన్ని ఆశ్రయించమని స్వామి అదిగో ఇక్కడ ఆదేశించి అనుగ్రహాన్ని విశ్వానికి కలిగిస్తున్నారు. అధికారులు అనధికారులు భక్తులు చక్కనైనటువంటి మత పెద్దలు జియంగార్లు అందిస్తున్నటువంటి ఆ వస్తుద్రవ్య విశేషాలతో స్వామి స్నపన తిరుమంజన విశేషాన్ని స్వీకరించి అదిగో ఆనంద కర్పూర నీరాజనాన్ని అందుకుంటున్నారు. శ్రేయకాంతాయ కళ్యాణ నిధయే నిధయేర్థినాం శ్రీ వెంకట నివాసాయ శ్రీనివాసాయ మంగళం అంటూ చక్కగా అద్భుతమైనటువంటి ఆనంద కర్పూర మంగళ నీరాజనాలు అందుకున్నటువంటి స్వామి సద్యోదత్తమైనటువంటి ఫల పుష్ప ఆరాధనతో కూడిన నైవేద్య విశేషాలను పుష్పహారతిని ఫలహారతిని అందుకుంటూ సమస్త ఫలాలను విశ్వానికి భక్తులకు కలిగి స్నపన తిరుమంజనాన్ని అందుకున్నారు. ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద అంటూ భక్తులు ఆ దేవదేవుడిని కనులారా దర్శిస్తూ స్మరిస్తూ ఉండగా అద్భుతమైన మంగళవాద్య ధ్వని విశేషాలతో అదిగో ఆశీర్వదిస్తున్నారు. शीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदकं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा अतोज्यायागुष्ठपूरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वमुदय पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामत् साधनानशने अभि तस्मात् विराट जायत विराजो अधिपूरुषः स जातोऽत्यरिच्यत पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवायज्ञमतन्वत वसन्तो अस्याधीराज्यम्
ग्रीष्मयुद्धः शरद्धविः सप्तस्यासन्परिधयः त्रिसप्तसमिधः कृताः देवायज्ञम् धन्वानाः अभघ्नन् पुरुषम् वशुम् यज्ञम् बर्हिषि प्रोक्षन् पुरुषम् जातमग्रतः तेन देवा यजन्त साध्या ऋषयश्च ये तस्मात् यज्ञात् सर्वहुतः सम्भृतम् वृषधाज्यम् पशुकुस्ताकुश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्मात् यज्ञात् सर्वहुतः रजसामानि जज्ञिरे छन्दागोऽधिजज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा जायन्त एकेजो भयादतः गावो हजज्ञिरे तस्मात् तस्माज्जत अजावयः यत्पुरुषम् यदधुः तदिधा व्यकल्पयन् मुखम् किमस्य कौ बाहु काभूरूपादामुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरोदस्य यद्वैश्यः पद्भ्यागोषोद्रो जायत चन्द्रमा मनसो जातः चक्षुः सूर्यो जायत मुखादिन्द्रश्चाग्निश्च प्राणात् वायुरजायत नाभ्याधीदन्तरिक्षम् शीर्ष्णाद्योः समवर्तत पद्भ्याम् भूमिर्दिशश्रात्रात् तथा लोकागोमकल्पयन् वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसस्तु पारे सर्वाणि रूपाणि धीरः नामानि कृत्वाभिवदनयदास्ते धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वा प्रदिशश्च दस्रः तमेवम् विद्वानमृत इह भवति अन्यः पन्था अजनाय रात्रमुत्तमर्भवति सर्वस्याप्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वम् जयति हरिः ओम् என்னையறைந்தகணங்கள் விளையாடு விளையங்கண் விளையாடு பழங்கொண்டு எங்கத்தன போதமிருந்து அக்காரம்பாலில் கலந்தார்கள் திரிபுரம் வேதி திருப்பாய் குடத்தையுரொட்டி இளம்பெல்லையில் அரண்டனர் பாலம் தயரம் கரைந்துரிமேல் வைத்தவெண்ணாயம் என்பதனால் பிறன் முன் வாழோலை கட்டி கனிகள் உதிரையம்பி நீ பிறந்த திருநல்லால் புக்கு முழுடி அலைந்த பொன்மே தலையமில்லாதால் அப்பின்ன கண்ணவிரானை பால் மலையில் பொதுவாய்க்கால் பட்டாய் பிரான் சொன்னவான் கண்ணவிரானை உகந்த பட்டாய் பிரான் சொன்னவான்